गौरी दशकम्। लीलालब्धस्थापितलुप्ता किल लोकां लोकातीतैर्योगिभिरन्तश्चिरमृग्यां बालादित्यश्रेणिसमानद्युतिपुञ्जां गौरीमम्बामम्बुरुहाक्षीमहमीडे गौरीमम्बामम्बुरुहाक्षीमहमीडे प्रत्याहारध्यानसमाधिस्थितिभाजां नित्यं चित्ते निर्वृतिकाष्ठां कलयन्तीं सत्यज्ञानानन्दमयीं तां तनुरूपां गौरीमम्बामम्बुरुहाक्षीमहमीडे गौरीमम्बामम्बुरुहाक्षीमहमीडे चन्द्रापीडानन्दितमन्दस्मितवक्त्रां चन्द्रापीडालङ्कृतनीलालकभाराम् इन्द्रोपेन्द्राद्यर्चितपादाम्बुजयोग्मां गौरीमम्बामम्बुरुहाक्षीमहमीडे गौरीमम्बामम्बुरुहाक्षीमहमीडे आदिक्षान्तामक्षरमूर्त्या विलसन्तीं भूते भूते भूतकदम्बप्रसवित्रीं शब्दब्रह्मानन्दमयीं तां तटिदाभां गौरीमम्बामम्बुरुहाक्षीमहमीडे गौरीमम्बामम्बुरुहाक्षीमहमीडे मूलाधारादुत्थितविद्याविधिरन्ध्रं सौरं चान्द्रं व्याप्य विहारज्वलिताङ्गीं येयं सूक्ष्मा सूक्ष्मतनुस्तां सुखरूपां गौरीमम्बामम्बुरुहाक्षीमहमीडे गौरीमम्बामम्बुरुहाक्षीमहमीडे नित्यः शुद्धो निष्कलयेको जगदीशः साक्षी यस्या सर्गविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नीं गौरीमम्बामम्बुरुहाक्षीमहमीडे गौरीमम्बामम्बुरुहाक्षीमहमीडे यस्याक्षुक्षौलीनमखण्डं जगदण्डं भूयो भूयः प्रादुरभूदुत्थितमेव पत्या सार्धं तां रजताद्रव्यरन्तीं गौरीमम्बामम्बुरुहाक्षीमहमीडे गौरीमम्बामम्बुरुहाक्षीमहमीडे यस्यामोतं प्रोतमशेषं मणिमाला सूत्रे यद्वत् क्वापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीयां गौरीमम्बामम्बुरुहाक्षीमहमीडे गौरीमम्बामम्बुरुहाक्षीमहमीडे नानाकारैः शक्तिकदम्बैः भुवनानि व्याप्य स्वैरं क्रीडति येयं स्वयमेका कल्याणीं तां कल्पलतामानतिभाजां गौरीमम्बामम्बुरुहाक्षीमहमीडे। गौरीमम्बमम्बुरुवाक्षीममीडे आशापाशक्लेशविनाशं विदधानां पादाम्भोजध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गरां तामभिरामां गौरीमम्बमम्बुरुहाक्षीममीडे गौरीमम्बमम्बुरुहाक्षीममीडे प्रातःकाले भावविशुद्ध प्रणिधानात् भक्त्या नित्यं जल्पति गौरी दशकं यः वाचां सिद्धिं सम्पदमग्र्यां शिवभक्तिं तस्यावश्यं पर्वतपुत्री विदधाति तस्यावश्यं पर्वतपुत्री विदधाति।